ॐ स्रां श्रीं स्रौं सः चन्द्राय नमः। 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 ॐ स्रां श्रीं स्रौं सः चन्द्राय नमः।
ॐ स्रां श्रीं स्रौं सः चन्द्राय नमः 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 ॐ स्रां श्रीं स्रौं सः चन्द्राय नमः
ॐ श्रां श्रीं स्रौं सः चन्द्राय नमः ॐ श्रां श्रीं स्रौं सः चन्द्राय नमः ॐ श्रां श्रीं स्रौं सः चन्द्राय नमः ॐ श्रां श्रीं स्रौं सः चन्द्राय नमः